विष्णुर्विष्णुर्विष्णुः अद्यः पुनःनितिथि विशिष्ट भूप्रदेशे वैशाख्य मासे कृष्णपक्षद्यः चतुर्थ्यङ्गते पञ्चम्यां तिथौ मृगशिरनामधेय अनुराधानामधेय नक्षत्रे बिच्छराशि स्थिते चन्द्रमसि मीनराशि स्थिते भास्कर एवं यथास्थानावस्थिते तु भौमादिग्रहयोगलग्नकरणमुहूर्तकांशकेषु एवं विद्याविशेषणविशिष्टायां शुभपुण्यतिथौ यजमानस्य भरद्वाजगोत्राणां श्रीमता नमिता वर्मण्यः तस्यः पुत्रायां जगन्नाथवीरवर्मण्यः यजमानस्य सर्वरिष्टखण्डनसिद्ध्यर्थे सर्वकार्यसिद्ध्यर्थे सर्वदुःखनिवारणार्थे तथा शरीर आरोग्यनिमित्ते शुभफलप्राप्त्यार्थे श्री श्री सिद्धबलभद्रचन्द्राय वटमहापुरुषाय सहितेन आदित्यादि नवग्रह सम्यक रूपेण एकादशस्ता फलदा भवन्तु शुभं भवतु अयमारंभ शुभाय भवन्तु। ओं नमो भगवते वासुदेवाय ओं नमो भगवते वासुदेवाय ओं नमो भगवते वासुदेवाय सिद्धबलभद्रचन्द्राय सचन्दन तुलसीदल समर्पयामि समर्पयो अर्घ्यजलं तर्पयामि तर्पयः शांत प्रभु। ओम अद्य